रामः रामो रामाः रामं रामो रामान् रामेण रामाभ्यं रामैः रामाय रामाभ्यं रामेभ्यः रामात् रामाभ्यं रामेभ्यः रामस्य रामयोः रामाणां रामे रामयोः रामेषु राम रामो रामाः रामः रामो रामाः रामं रामो रामान् रामेण रामाभ्यं रामैः रामाय रामाभ्यं रामेभ्यः रामात् रामाभ्यं रामेभ्यः रामस्य रामयोः रामाणां रामे रामयोः रामेषु राम रामो रामाः रामः रामो रामाः रामं रामो रामान् रामेण रामाभ्यं रामैः रामाय रामाभ्यं रामेभ्यः रामात् रामाभ्यं रामेभ्यः रामस्य रामयोः रामाणां रामे रामयोः रामेषु राम रामो रामाः रामाः रामो रामाः रामं रामो रामान् रामेण रामाभ्यं रामैः रामाय रामाभ्यं रामेभ्यः रामात् रामाभ्यं रामेभ्यः रामस्य रामयोः रामाणां रामे रामयोः रामेषु राम रामो रामाः।